नाम विश्वसेनापती अभवत्. 10 दिनांनी सह युद्धम् अकरोत्. ततः एकादशे दिवसे द्रोणाचार्य सेनापती अभवत्. सः 5 दिनांनी सेनापती आसीत्. 15 दिवसे सः वीरगतिं प्राप्तवान्. तदनन्तरं कर्णदिष्टव्यपर्यन्तं सेनापती अभवत्. तस्मिन् वीरगतिप्राप्ते अर्धदिनं मातुलः शल्य युद्धं कृतवान्. शेषे दिवसार्धे भीमदुर्योधनयोः गदायुद्धम् अभवत्. अस्य ऐतिहासिकस्य महायुद्धस्य त्रयोदशे दिनायुद्धे द्रोणाचार्यः कौरवपक्षस्य सेनापति आसीत्. तदा दुर्योधनः स्वविद्याय द्रोणाचार्यम् अतितरां प्रार्थितवान्. द्रोणाचार्यः अकथयत्, यदि अर्जुनः युद्धे कदाचित् सन्निहितः न भवेत् तदा नूनं तव जयो भवेत् इति श्रुत्वा दुर्योधनपत्न्याः संसप्तकनामकाः विधवराः अर्जुनं युद्धाय आहूय अन्यत्र दूरं नीतवन्तः. अयमेव अवसरः इति मत्वा द्रोणाचार्यः चक्रव्यूहं रचितवान्. यस्य भेदं पाण्डवपक्षे कोऽपि अर्जुनादन्यः न अजानात्. महाराजो युधिष्ठिरः अत्यन्तम् उद्विग्नः अभवत्. तदानीम् अर्जुनपुत्रः अभिमन्युः युद्धक्षेत्रं प्रति प्रतिष्ठः. यतः सः चक्रव्यूहभेदं विधिम् अजानात्, किन्तु चक्रव्यूहागारे सप्रीतिः पशुपतिः सिन्धुराजो जयद्रथः युधिष्ठिरः भीमः सहदेवः कुलान् आवृतवान्. अभिमन्युः एकाकी चक्रव्यूहमध्ये प्रविश्य अतीव पराक्रमेण युद्धं कृतवान्. बहून् वीरान् हतवान्. हाधिक अन्ते कृपः कर्णः अश्वत्थामा बृहद्बलः कृतवर्मा जयद्रथस्य सप्तयोद्धारः सम्मील्य अभिमन्युं निशस्त्रं कृत्वा एकाकिनां हतवन्तः. अभिमन्युः वीरगतिं लब्ध्वा अमरः अभवत्. धन्यवादः.